നമസ്തേ. സമൃദ്ധി വാർത്താः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी. वयनाड जिल्लायाः पडिञ्जारेत्तर प्रदेशात् आरभ्य कोळिकोड जिल्लायाः पूळितोड् प्रदेशं यावत् 54 राजस्थरीयरथ्या इति नूतनरथ्यायाः उद्घाटनात् परं 31 वर्षादपि स्वप्नरूपेण एव वर्तते. 31 वर्षात् पूर्वं 94-19 वर्षे तदीनन्तरमुख्यमन्त्री श्री के करुणाकरन् एव रथ्यायाः उद्घाटनकर्म अकरोत्. वयनाड देशे गिरिमार्गरहितरथ्या इति नाम्ना एषा पद्धतिः प्रसिद्धा स्वीकार्या च आसीत्. अतः परं मृदायाः अस्याः पद्धत्याः पुनःप्रायोजनार्थं जनानां कर्मसमितिभ्यां प्रारब्ध रिले समरः 1 दिने आयाति. पद्धत्याः पुनः साध्यतापठनं सर्वेक्षणं तात्कालिकपद्धतिरेखा च झटित्येव पूर्तीकरिष्यतीति मन्त्री श्री पी के मुहम्मद रियास् विधानसभायां न्यवेदयत्. पद्धत्यर्थं सक्रियरूपेण प्रवर्तितुं DR केळु टी सिद्दिक् इति MLA संघे स्तः. वामपक्षसङ्घस्य समायोजकः श्री TP रामकृष्णन् महोदयः सदैव पद्धत्यर्थं यत्नं करोति च. भारत रेल् संघः विविधविभागेषु कायिकमेखलासु उद्योगार्थिनां नियमनं कुर्वन्ति. दक्षिणपूर्व रेल् मेखलासु एव नियमनं. दक्षिण रेल्वे संघे 67 रिक्तताः, पूर्व रेल् मेखलायां 50 रिक्तताश्च सन्ति. अथ्लेटिक्स्, बॉक्सिंग, क्रिकेट, फुटबॉल, बास्केटबॉल, हॉकी, वेट् लिफ्टिंग तस्तिकायामेव नियमनानि विद्यन्ते. 18-15 वयसोः आभ्यन्तरे उद्योगार्थिनां कृते एव नियमनम्. अपेक्षकानां विद्याभ्यासयोग्यता च 10th परीक्षोत्तीर्णता एव. प्रतिमासवेतनं 18,000 आरभ्य 239 पर्यन्तं रूप्यकाणि भवन्ति. धन्यवादः.